हारनूपुरकिरीटकुण्डलविभूषितावयवशोभिनीं कारणीशवरमौलिकोटिपरिकल्प्यमानपदपीठिकां कालकालफणिपाशबाणधनुरङ्कुशामरुणमेखलां फालभूतिलकलोचनां मनसि भावयामि परदेवताम्। गन्धसारघनसारचारुनवनागवल्लिरसवासिनीं सान्ध्यरागमधुराधराभरणसुन्दराननशुचिस्मितां मन्थरायतलोचनाममलबालचन्द्रकृतशेखरीम् इन्दिरारमणसोदरीं मनसि भावयामि परदेवताम्। स्मेरचारुमुखमण्डलां विमलगण्डलं विमणिकुण्डलां हारदामपरिशोभमानकुचभारभीरुतनुमध्यमां वीरगर्वहरनूपुरां विविधकारणीशवरपीठिकां मारवैरिसहचारिणीं मनसि भावयामि परदेवताम्। भूरिभारधरकुण्डलीन्द्रमणिबद्धभूवलयपीठिकां वारिराशिमणिमेखलावलयवह्निमण्डलशरीरिणीं वारिसारवहकुण्डलां गगनशेखरीं च परमात्मिकां चारुचन्द्ररविलोचनां मनसि भावयामि परदेवताम्। कुण्डलत्रिविधकोणमण्डलविहारषड्दलसमुल्लसत् पुण्डरीकमुखभेदिनीं तरुणचण्डभानुतटिदुज्ज्वलां मण्डलेन्दुपरिवाहितामृततरङ्गिनीमरुणरूपिणीं मण्डलान्तमणिदीपिकां मनसि भावयामि परदेवताम्। वारनाननमयूरवाहमुखदाहवारनपयोधरां चारणादिसुरसुन्दरी चिकुरशेखरीकृतपदाम्बुजां कारणाधिपतिपञ्चकप्रकृतिकारणप्रथममातृकां वारणान्तसुखपारणां मनसि भावयामि परदेवताम्। पद्मकान्तिपदपाणिपल्लवपयोधराननसरोरुहां पद्मरागमणिमेखलावलयिनी विशोभितनितम्बिनीं पद्मसम्भव सदाशिवान्तमयपञ्चरत्नपदपीठिकां पद्मिनीं प्रणवरूपिणीं मनसि भावयामि परदेवताम्। आगमप्रणवपीठिकाममलवर्णमङ्गलशरीरिणीम् आगमायवशोभिनीमखिलवेदसारकृतशेखरीं मूलमन्त्रमुखमण्डलां मुदितनादबिन्दुनवयौवनां मातृकां त्रिपुरसुन्दरीं मनसि भावयामि परदेवताम्। कालिकातिमिरकुन्तलान्तघनभृङ्गमङ्गलविराजिनीं चूलिकाशिखरमालिका वलयमल्लिका सुरभिसौरभां कालिकामधुरगण्डमण्डलमनोहराननसरोरुहां कालिकामखिलनायकीं मनसि भावयामि परदेवताम्। नित्यमेव नियमेन जल्पतां भुक्तिमुक्तिफलदामभीष्टदां शङ्करेण रचितां सदा जपेत् नामरत्ननवरत्नमालिकाम्। ॐ श्रीमात्रे नमः।